हरि ओम नमो नमः। सच्चिदानंद घनस्वरूपं परमात्मानं हृदि निधाय पुनः पुनः प्रणम्य। साप्ताहिकः यः संस्कृत संसाधक संघ द्वारा वक्तव्य विषयः समुद्घोषितः वर्तते सः खलु अस्मिन् सप्ताहे तुल्यनिन्दा स्तुतिर्मौनी संतुष्टो येन केनचित्। अयं विषयः एनं विषयम् अवलम्ब्य किञ्चिदहं वक्तुमिच्छामि। स्वाभाविकतया उत्तमं जीवनं मानवस्य तदा एव भवति यदा यः मनुष्यः सद्गुणसम्पन्नः भवति। यदा यः मनुष्यः सर्वथा ये सद्गुणाः सन्ति तत्र रतिं करोति। सद्गुणसम्पन्नता यदि जीवने आयाति चेत् तदा तस्य मानवस्य जीवनम् उत्कृष्टं भवति। परमात्मा अस्मिन् विषये कथयति यः भक्तिमान् सः मे प्रियः। किन्तु नवविधासु भक्तिषु यां कामपि भक्तिं समाश्रित्य मद्भजनं करोति स मे प्रियः। यो यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। किन्तु हे अर्जुन, सततयुक्ताः अपि भक्ताः यदि स्तुतिपरके हर्षं निन्दां श्रुत्वा दुःखं तदा ते विचलितचेताः भवन्ति, तदा तेषां मनः क्षुभितं, हर्षे च अतिप्रहृष्टं, तदा मनसि भक्तिभावः एव न स्थिरो भवति। अतः सदा सर्वदा यः स्थिरमतिः, यः दृढव्रतः, यः मयि तथा आसक्तः सर्वथा, यत् करोषि यदश्नासि यज्जुहोसि ददासि यत् यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणम्। हे कौन्तेय, यदि जीवने स्थिरमतिः न दृढव्रतः न दृढता न तादृशम् एकमेव लक्ष्यं न तदा सः तत्कुरुष्व मदर्पणं कर्तुं न शक्नोति। यतोहि तेन तत् कृतमेव न, तस्य तु मनः सर्वत्र भ्रमणं करोति, निन्दां श्रुत्वा दुःखितचेतः, स्तुतिं श्रुत्वा प्रमुदितचेतः, तदा तादृशस्य मनुष्यस्य यः स्थिरमतिः न, तादृशस्य मनुष्यस्य भक्तिः कथं स्थिरा भवितुम् अर्हति। हे अर्जुन, अहं तु भक्त्या एव तुष्टः भवामि, न तु गुणैः। अहं तु भक्त्या एव, नाहं वसामि वैकुण्ठे, योगिनां हृदये नहि। मद्भक्ताः यत्र गायन्ति तत्र तिष्ठामि नारद, आगच्छामि। अतः हे अर्जुन, तव या भक्तिः सा दृढा, त्वं मे प्रियः। अतः कथयामि मम जीवने के प्रियाः, ये भक्तिमन्तः, येषां मतिः स्थिरा, येषां निवासे मतिः स्थिरता मायाबद्धता न, यतोहि मानवः यदा बद्धः भवति
बद्धः तु बद्धः एव, मुक्तः कथं भवितुम् अर्हति? एकस्मिन्नेव स्थाने स्थित्वा सः बद्धः भवति. बद्धजीवः कदापि मुक्तजीवनः भवितुं नार्हति, मुक्तस्वरूपः भवितुं नार्हति. अत एव तु शुकदेवेन प्रार्थितः क्षन्तव्यः, व्यासेन प्रार्थितः शुकोऽपि कथयति, शुकदेवोऽपि कथयति, हे वत्स, गर्भं विहाय त्वं बहिर्याहि, कथयति बहिर्नयामि यस्मिन् ग्रहीष्यति मुपसर्पति विष्णु माया. अस्तु, नमो नमः. इतोधिकं पुनः पश्चादहं वक्ष्यामि.